शुभसन्ध्या। अद्य चर्चां कुर्मः संस्कृतसाहित्यस्य प्रश्नोत्तराणां सम्पर्के। प्रथमभागे वयम् अधिकाधिकः वेद पुनश्च उपनिषदानां सम्पर्के छन्द अलङ्काराणां सम्पर्के एव चर्चितवन्तः। सत्रेऽस्मिन् वयं चर्चां कुर्मः केचन रामायणमहाभारतसन्दर्भीयप्रश्नान् एव। अत्यन्तमहत्त्वपूर्णप्रश्नाः सन्ति एव। प्रारम्भं कुर्मः एव। ततः पूर्वं भवन्तः एतदपि किञ्चित् अवगच्छन्तु, जानन्तु। संस्कृतभारती उत्कलपक्षतः ऐषमः प्रान्तप्रशिक्षणवर्गस्य आयोजनं भवति बलाङ्गिरजनपदे एव। अतः भवन्तः अवश्यं तत्र समागच्छन्तु। यथा अहं संस्कृतेन सम्भाषणं करोमि, अहं यथा संस्कृतेन वदामि, तथैव यदि भवन्तः वक्तुम् इच्छन्ति तर्हि अस्मिन् वर्गे निश्चयेन आगच्छन्तु। वर्गदिनाङ्कः भवति एव जून् मासस्य 5 दिनाङ्कतः 16 दिनाङ्कपर्यन्तमेव प्रचलिष्यति। वर्गशुल्कम् अत्यन्तं स्वल्पम् अस्ति, 700 वर्तते। आवासीय वर्गः अस्ति, तत्रैव भोजनं निवासः सर्वं भविष्यति। पुनश्च ये महिलाः सन्ति तेषां कृते अपि भिन्नरूपेण तासां कृते भिन्न आवासीय व्यवस्था अपि भवति एव। पूर्वमपि भवन्तः पञ्जीकरणं कर्तुम् अर्हन्ति। पञ्जीकरण लिङ्क् अत्रैव उपलभ्यते एव। अधिकं ज्ञातुमपि एतैः साकं भवन्तः सम्पर्कं कर्तुमपि अर्हन्ति एव। सम्पर्कसङ्ख्या अपि अत्र वर्तन्ते। एतैः महोदयैः साकमपि भवन्तः सम्पर्कं कर्तुम् अर्हन्ति एव। तर्हि आरम्भं कुर्मः अद्यतनसत्रं प्रश्नोत्तराणां। प्रथमप्रश्नः अस्ति, महाभारतस्य नामान्तरं किम् अस्ति? महाभारतं यद् अस्ति, महाभारतस्य अन्यनाम किम् अस्ति? जयकाव्यम् अथवा व्यासकाव्यं, पुराकल्पः, आदिकाव्यम्? समीचीनम् उत्तरं ये जानन्ति भवन्तः अपि वक्तुम् अर्हन्ति एव। महाभारतस्य नामान्तरं किम् अस्ति? पश्यामः चेत् तत्र समीचीनम् उत्तरं भवति प्रथमविकल्प एव जयकाव्यम् इति। प्रथमविकल्प जयकाव्यम् एतस्य समीचीनम् उत्तरं भवति। यथा जयकाव्यम् इति अस्ति, तस्य इतोपि नाम द्वयं भवति एव। शतसहस्रीसंहिता इति। शतसहस्रीसंहिता इति तस्य अन्य एकापि नाम भवति। पुनश्च जयसंहिता अपि भवति, तदेव जयकाव्यम् उच्यते। पुनश्च भारतो पञ्चमवेदोऽपि तस्य अन्य एकं नाम अपि भवति एव। अतः महाभारतस्य इतोपि नाम त्रयं भवति। शतसहस्रीसंहिता, जयसंहिता, भारतं पञ्चमवेदौ नाम्नापि प्रसिद्धं भवति एव। सामान्यरूपेण अपि महाभारतसम्पर्के अस्ति, अतः किञ्चित् जानीमः। प्रारम्भिकसमये एव महाभारतं यदा व्यासदेवः नाम वेदव्यासः रचनां करोति, तस्मिन् समये सः प्रारम्भिकश्लोकं लिखति एव। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवी सरस्वतीं चैव ततो जयम् उदीरयेत्। इत्युक्ते अत्र भवन्तः द्रष्टुम् अर्हन्ति, अत्र प्रथमश्लोकः अस्ति, अत्र जयम् इत्युक्ते महाभारतस्य नाम एव आगच्छति। एकवारं पुनश्च मङ्गलाचरणं श्रावयामि। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवी सरस्वतीं चैव ततो जयम् उदीरयेत्। एतस्य रचनाकारी यदि पश्यामः चेत् वेदव्यासः भवति। लेखकः भवति श्रीगणेशः। प्रचारकः पश्यामः चेत् वैशम्पायनं, पुनश्च सूत, जैमिनी एते सर्वे, पैलः एते सर्वे एव भवन्ति एतस्य प्रचारकः। महाभारतस्य श्लोकसङ्ख्या भवति एव एतावत् भवति 10,000 अधिक 1,00,000 एव अत्र श्लोकाः सन्ति। रचनाकाले यदि पश्यामः चेत् ख्रीष्टपूर्व 12 इष्टपूर्व इति अपि जनानां जनश्रुति वर्तते एव। एतत् श्लोकमपि प्रदाय अपि प्रश्नः भवितुम् अर्हति। नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। एतत् श्लोकं कुतः गृहीतः अस्ति तत्र भवन्तः वक्तुम् अर्हन्ति महाभारतात् इति। अस्तु, परवर्ती प्रश्नं प्रति गच्छामः। द्वितीयप्रश्नं प्रति। श्रीमद्भगवद्गीता सन्निहिता अस्ति। श्रीमद्भगवद्गीता सन्निहिता अस्ति। अयं प्रश्नः अपि महाभारतसन्दर्भात् एव अस्ति एव। प्रश्नः भवति, श्रीमद्भगवद्गीता सन्निहिता अस्ति महाभारतस्य कस्मिन् पर्वणि? इत्युक्ते यद् श्रीमद्भगवद्गीता वयं जानीमः कृष्णस्य मुखनिःसृतवाणी अस्ति, तदेव श्रीमद्भगवद्गीता महाभारतस्य कस्मिन् पर्वणि एव अस्ति इति अत्र प्रश्नं करोति। शान्तिपर्वणि, भीष्मपर्वणि, अनुशासनिकपर्वणि, स्वर्गारोहणपर्वणि? 4 विकल्पाः सन्ति एव। भवन्तः अपि समीचीनम् उत्तरं किं भवति वक्तुम् अर्हन्ति एव। ततः पूर्वं समीचीनम् उत्तरम् अत्र पश्यामः चेत् भीष्मपर्वणि एव भवति समीचीनम् उत्तरं। यतोहि भीष्मपर्वणि किं भवति, प्रारम्भिकसमये अत्र युद्धस्य प्रारम्भिकस्थितिः भवति। तत्र भीष्मः एव युद्धस्य सेनापतिः भवति, कौरवानां सेनापतिः भवति। तस्मिन् समये एव श्रीकृष्ण अर्जुनं श्रीमद्भगवद्गीतामेव श्रावयति। तदेव अतः सम्यक् उत्तरम् अत्र भवति भीष्मपर्वणि इति। 18 यदि पश्यामः चेत् महाभारते 18 पर्वणि सन्ति एव।
सामान्यरूपेण अष्टादश पर्वणि एव नामानि जानीमः एव, पर्वणः नामानि जानीमः। प्रारम्भिकपर्व अस्ति आदिपर्वः। आदिपर्वे किमस्ति, परिचयः अस्ति, पुनश्च ये खलु राजकुमाराः सन्ति इत्युक्ते कौरवाणां पुनश्च पाण्डवानाम् एतेषां लालनपालनविषये जन्मविषये अत्र वर्णितः भवति। सभापर्व अस्ति, अत्र किं भवति, सभापर्वे हस्तिनापुरस्य निर्माणं भवति, अत्र सभा भवति, दूतक्रीडा भवति, तत्र पाण्डवानां पुनश्च वनगमनम् इत्यादि विषये वर्णितः अस्ति। वनपर्व पाण्डवानां वनेनिवासं 12 वर्षाणि तेषां वनेनिवासः एव तत्र वर्णितः भवति। विराटपर्व राजा विराटस्य राज्ये पाण्डवानाम् एकवर्ष अज्ञातवासविषये वर्णितः अस्ति। उद्योगपर्व युद्धस्य सज्जता भवति, उद्योगपर्वे महाभारतयुद्धार्थं सज्जता भवति। भीष्मपर्व पश्यामः चेत् भीष्मपर्वे महाभारतयुद्धस्य प्रथमभागः अस्ति, इत्युक्ते महाभारतयुद्धस्य प्रथमभागः भवति, युद्धस्य प्रथमभागः, पुनश्च भीष्मः कौरवाणां सेनापति, पुनश्च श्रीमद्भगवद्गीता अपि श्रीकृष्णः अर्जुनं श्रावयति। द्रोणपर्व युद्ध निरन्तरं चलति, भीष्मस्य मृत्युः परमेव द्रोणः युद्धे सेनापति भवति। पुनश्च कर्णपर्व, कर्णपर्वे द्रोणाचार्यस्य मृत्युः परमेव कर्णः एव युद्धे सेनापति भवति, एतद् भवति कर्णपर्व। शल्यपर्व युद्धस्य अन्तिमस्थितिः, अन्तिमभागः, तत्र शैल्यः एव कौरवाणाम् एव सेनापति भवति एव। पुनश्च सौप्तिकपर्व, सौप्तिकपर्वे किं भवति, सर्वे शयनरताः सन्ति, पाण्डवानां 5 पुत्राः, तस्मिन् समये अश्वत्थामा समागत्य एव तेषां हत्यां करोति। परवर्ती समये भवति स्त्रीपर्व, स्त्रीपर्वे ये खलु मृत्युवरणं मृतवन्तः तेषां कृते गान्धारी मृतानां कृते शोकसभायाः आयोजनं करोति, पालनमपि करोति। परवर्ती समये अस्ति शान्तिपर्व, भीष्मस्य निर्देशानुसारं युधिष्ठिरः राज्याभिषेकः भवति, शान्तिः अत्र विराजमानः भवति। तावत्पर्यन्तं तु भीष्मः जीवितः भवति, भीष्मस्य निर्देशानुसारं युधिष्ठिरस्य किं भवति, राज्याभिषेकः भवति। परवर्ती समये अनुशासनपर्व, अनुशासनपर्वे भीष्मस्य अन्तिम उपदेशः युधिष्ठिराय भवति, कथं राज्यशासनं करणीयं, कथं कार्यं करणीयम् इत्यादि विषयः वदति। अश्वमेधिकपर्व, युधिष्ठिर अश्वमेधयज्ञस्य आयोजनं करोति। तथैव अन्तिमपर्व चतुष्टयम् आश्रमसिकपर्व, धृतराष्ट्रगान्धारी एतेषां सर्वेषां वनगमनं भवति। मौच्छल्यपर्व यादवानां परस्परमध्ये कलहो भवति। पुनश्च महाप्रस्थानिकपर्व युधिष्ठिरस्य भ्रातॄणां च मोक्षस्य प्रथमांश, ते मोक्षप्राप्तिनिमित्तं गच्छन्तः सन्ति। स्वर्गारोहणपर्व पाण्डवानां स्वर्गयात्रा, एतावत् एव 18 पर्वणः एव तत्र महाभारते एव उल्लिखिताः सन्ति एव। पुनश्च यदि पश्यामः सामान्यरूपेण चेत् कस्मिन् पर्वे कति अध्यायाः सन्ति, कति श्लोकाः सन्ति, एतदपि भवन्तः द्रष्टुम् अर्हन्ति। सर्वबृहत् यदि पर्वः यदि पश्यामः चेत् तद् भवति एव वनपर्व। वनपर्वे प्रायः 11 सहस्र श्लोकाः सन्ति, पुनश्च 41,240 अध्यायाः सन्ति एव। तथैव यदि पश्यामः चेत् लघुपर्व इति पश्यामः चेत् स्वर्गारोहणपर्व एव सर्वाधिक लघु भवति, अत्र 5 अध्यायाः सन्ति, 1,200 श्लोकाः सन्ति एव। भवतु नाम सम्प्रति परवर्ती प्रश्नं प्रति गच्छामः। एतत् सामान्यरूपेण महाभारतस्य एव मृतमेव आसीत्। परवर्ती प्रश्नः अस्ति, उज्ज्वलो नीलमणिः किमभूत् ग्रन्थो अस्ति। उज्ज्वलो नीलमणिः किं भूतो ग्रन्थो अस्ति, कीदृश नाम एतत् किं ग्रन्थः अस्ति, काव्यग्रन्थः, पुराणग्रन्थः, आलङ्कारिकग्रन्थः, वैदिकग्रन्थः। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। उज्ज्वलो नीलमणिः किं भूतो ग्रन्थो अस्ति, काव्यग्रन्थः, पुराणग्रन्थः, आलङ्कारिकग्रन्थः, वैदिकग्रन्थः। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। एतद् किं ग्रन्थं भवति इति पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति एव आलङ्कारिकग्रन्थः। अत्र समीचीनम् उत्तरं किं भवति, आलङ्कारिकग्रन्थः भवति एतत्। परवर्ती प्रश्नं प्रति गच्छामः। सम्यक् उत्तरम् अत्र भवति आलङ्कारिकग्रन्थः। परवर्ती प्रश्नः अस्ति, वैराग्यशतकस्य रचयिता कः। वैराग्यशतकस्य रचयिता कः, राघवभट्टः, मुरारिमिश्रः, रघुत्तमं यतिः, भर्तृहरिः। वैराग्यशतकस्य रचनाकारः कः। मित्राणि पश्यामः चेत् तत्र समीचीनम् उत्तरं भवति, वैराग्यशतकस्य रचनाकारः भवति एव भर्तृहरिः एव। वैराग्यशतकस्य रचनाकारः भर्तृहरिः। भर्तृहरिविषये सामान्यरूपेण वदामि, भर्तृहरिः अग्रजः भवति विक्रमादित्यस्य। तस्य कृति चतुष्टयम् एव समाजे सम्प्रति उपलभ्यते। व्याकरणस्य कृते तस्य महत् योगदानम् आसीत्। व्याकरणग्रन्थः भवति वाक्यपद्यस्य सः रचनाकारः।
पुनश्च वैराग्यशतकं, शृङ्गारशतकम्, इतोपि नीतिशतकम्। एवं प्रकारेण तस्य कृतिचतुष्टयम् एव समाजे समुपलभ्यते। शतकत्रयम् अपि तस्य एव प्रसिद्धं भवति। जनाः अपि वदन्ति शतकत्रयं कस्य कृतिः भवति, शतकत्रयं भवति एव भर्तृहरेः एव। शतकत्रयम् इत्युक्ते वैराग्यशतकं, शृङ्गारशतकं, नीतिशतकं, शतकत्रयं। पुनश्च व्याकरणस्य क्षेत्रे अमूल्य अवदानं भवति, तद्वर्तते एव वाक्यपद्यम् इति। परवर्ती प्रश्नं प्रति गच्छामः। पञ्चमप्रश्नः किम् अस्ति पश्यन्तु। कालिदासस्य एकं खण्डकाव्यं मेघदूतम्, अपरं तु किम्? कालिदासस्य कृतितः एव प्रश्नाः सन्ति। कालिदासस्य एकं खण्डकाव्यद्वयमस्ति। एकं खण्डकाव्यं भवति मेघदूतम्, अन्यमेकं खण्डकाव्यं किम् अस्ति? मालविका अग्निमित्रं, ऋतुसंहारः, गीतगोविन्दः, न किमपि? समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। कालिदासस्य अन्यमेकं खण्डकाव्यं किम् अस्ति? पश्यामः चेत् कालिदासस्य सप्तकृतयः सन्ति। कति कृतयः सन्ति? प्रसिद्धानि सप्त प्रसिद्धानि कृतयः सन्ति। तेषु महाकाव्यद्वयं, नाटकत्रयं, नाटकानामपि रूपकमपि लिखितं भवति, पुनश्च खण्डकाव्यद्वयम्। एकं खण्डकाव्यं भवति मेघदूतम्, अपरम् एकं भवति ऋतुसंहारः। प्रथमं खण्डकाव्यं भवति मेघदूतं, द्वितीयम् अस्ति ऋतुसंहारः। पुनश्च ऋतुसंहारः तस्य प्रथमकृतिः अपि भवति एव। इतोपि तद् महाकाव्यद्वयम् अपि वदामि। एकं भवति कुमारसम्भवं, पुनश्च रघुवंशम्। एतद्द्वयं भवति तस्य महाकाव्यद्वयम्। अन्यं त्रयं किमस्ति? नाटकम्। एकम् अस्ति अभिज्ञानशाकुन्तलं, यद् भवति तस्य प्रसिद्धं नाटकं। पुनश्च मालविक अग्निमित्रं, पुनश्च विक्रमोर्वशीयम्। एतानि त्रीणि नाटकानि, मालविक अग्निमित्रं, विक्रमोर्वशीयम्, अभिज्ञानशाकुन्तलं, त्रीणि नाटकानि। पुनश्च खण्डकाव्यं द्वयम्। एकं भवति मेघदूतम्, अन्यमेकं भवति ऋतुसंहारः। उपमा कालिदासस्य अपि प्रसिद्धं भवति। एतदपि किञ्चित् स्मरणे स्थापनीयं भवतु। नाम कालिदासस्य विषये तु स्वतन्त्र वीडियो अस्ति, तद् भवन्तः द्रष्टुम् अर्हन्ति। ऐ बटन् मध्ये तस्य लिङ्क् अस्ति। परवर्ती प्रश्नं प्रति गच्छामः। मा निषाद प्रतिष्ठा त्वगमं शाश्वतिः क्षमा इति पद्यं कुत्रत्यम्? एतत् खलु यत् पद्यमस्ति, मा निषाद प्रतिष्ठां त्वम् आगम शाश्वतिः समा इति पद्यं कुत्रत्यम्? रामायणस्थं, महाभारतीयं, चाणक्यनीति अथवा शङ्कराचार्यकृतं? समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। मा निषाद प्रतिष्ठां त्वम् आगम शाश्वती समा। एतत् वाक्यं कुत्रत्यं वर्तते? एतत् भवन्तः अपि वक्तुम् अर्हन्ति एव। पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति। एतत् प्रसिद्धं वाक्यं भवति रामायणस्थं। रामायणस्य एतद् वाक्यं वर्तते एव। परवर्ती प्रश्नं प्रति गच्छामः। रामायणविषये अपि संक्षेपेण वदामि। आदिकाव्यं किम् इत्युक्ते रामायणं भवति एव। पुनश्च आदिकविः कः? वाल्मीकि एव भवति। परवर्ती प्रश्नं प्रति गच्छामः। यदि हस्ति न अन्यत्र यद् हस्ति न तत् क्वचित् इत्यत्र इयम् अभिप्रेत। वाक्यम् एकवारं पुनश्च वदामि। यदि हस्ति न अन्यत्र यद् हस्ति न तत् क्वचित् इत्यत्र इह शब्दे किम् अभिप्रेतम्? इह इति पदम् अत्र द्रष्टुं पारयन्ति। यत् जुक्त इह जुक्त अस्ति, सन्धिविच्छेदं भवति। अत्र इह इति शब्दं कुत्र इह इति पदं कस्मै प्रयुक्तं भवति एव? श्रीमद्भागवतं, महाभारतम्, अग्निपुराणं, ब्रह्मसूत्रं। कदाचित् यदि भवन्तः दूरदर्शनेषु महाभारतं दृष्टवन्तः, यत् खलु स्टार् प्लस् मध्ये आगच्छति, तत्र एतद् वाक्यं भवति एव। तत्रापि भवन्तः एतद् वाक्यं श्रोतुमपि पारयन्ति। भवतु उत्तरं तु ज्ञातवन्तः एव। अत्र समीचीनम् उत्तरं भवति। अत्र इह इति शब्दस्य अर्थं भवति महाभारतं। कथनस्य अभिप्रायः भवति, एतस्य श्लोकस्य अर्थं भवति यद् इह अस्ति तद् अन्यत्रापि अस्ति। इत्युक्ते महाभारते यद् किमपि अस्ति तद् अन्यत्रापि अस्ति। तद् अन्यत्र यद् इह अस्ति, यत् अत्र नास्ति, यद् इह यन्न हस्ति, अत्र यद् नास्ति इत्युक्ते महाभारते यद् नास्ति तद् अन्यत्रापि नास्ति। अतः अत्र इह इति शब्दस्य अर्थं भवति महाभारतम् इति। परवर्ती प्रश्नं प्रति गच्छामः। विद्यावतां कस्मिन् ग्रन्थे परीक्षा? विद्यावतायाः परीक्षा कस्मिन् ग्रन्थे परीक्षा भवति? श्रीमद्भागवते, रामायणे, महाभारते, विष्णुपुराणे। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। अत्र विद्यावतां कस्मिन् ग्रन्थे परीक्षा भवति? पश्यामः चेत् तत्र समीचीनम् उत्तरं भवति महाभारते एव। महाभारते एव विद्यावताम् एव परीक्षा भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। पाणिनिना विरचितं नाटकं किम्? वयं तु इदानीं पर्यन्तं जानीमः पाणिनिना प्रसिद्धं
रचना भवति अथवा प्रसिद्धा कृति भवति एव पाणिनि अष्टाध्यायी व्याकरणमेव। किन्तु तेन अपि एकं नाटकं विरचितम् इति भवन्तः प्रारम्भिकसमये शृण्वन्ति। तथापि भवन्तु पाणिनिना विरचितं नाटकं किं, प्रसिद्धं नाटकं किम् अस्ति? मृच्छकटिकम्, अविमारकं, जाम्बवती परिणयम्, अनर्धराघवम्। समीचीनम् उत्तरं किम् अस्ति भवन्तः वक्तुम् अर्हन्ति एव। पाणिनिना विरचितं नाटकं किम् अस्ति? पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति जाम्बवती परिणयम् इति। अत्र समीचीनम् उत्तरं किं भवति? जाम्बवती परिणयम् इति। अन्येषां नाटकानां विषये अपि सामान्यज्ञानं भवेत् एव। यथा विकल्पाः सन्ति। मृच्छकटिकं शूद्रकस्य एव प्रसिद्धा कृतिः भवति एव मृच्छकटिकम्। अतः एतद् उत्तरमेव ज्ञातव्यम् अस्ति, अत्यन्तं महत्त्वपूर्णः भवति एव। बहुवारं प्रश्नाः अपि आगच्छन्ति एव। मृच्छकटिकस्य रचनाकारः कः अस्ति अथवा शूद्रकस्य तेषु का रचना अस्ति? अतः समीचीनम् उत्तरं भवति मृच्छकटिकस्य अपि रचना भवति एव शूद्रकं। पाणिनिना विरचितं नाटकं भवति जाम्बवती परिणयम् इति। परवर्ती अस्ति एतेषु प्राचीनतमो वर्तते। अधोलिखिते ये सन्ति तेषु सर्वप्राचीनतमं किम् अस्ति? नाट्यशास्त्रं, व्याकरण, महाभाष्यं, न्यायसूत्रं, वेदः। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। अत्र समीचीनम् उत्तरं किम् अस्ति? अत्यन्तं सरलः एव प्रश्नः अस्ति। समीचीनम् उत्तरं भवति वेदः इति। सर्वप्राचीनतमं भवति वेदम् इति। वेदात् परमेव आगच्छति न्यायसूत्रम् इत्युक्ते वेदान्तं। पुनश्च अस्ति महाभाष्यं, यस्य रचनाकारः भवति एव महर्षि पतञ्जलि। न्यायसूत्रस्य रचनाकारः भवति महर्षि वादरायणः। पुनश्च अस्ति व्याकरण महाभाष्यं, महाभाष्यस्य रचनाकारः भवति महर्षि पतञ्जलि। तदनु अस्ति नाट्यशास्त्रं, नाट्यशास्त्रस्य रचनाकारः भवति भरतमुनिः। अतः एतेषां विषयेपि सामान्यज्ञानम् आवश्यकमेव। परवर्ती प्रश्नं प्रति गच्छामः। अलङ्कारशास्त्रस्य प्रवर्तकः आचार्यः कः? अलङ्कारशास्त्रस्य प्रवर्तकः आचार्यः प्रारम्भिक आचार्यः कः भवति? वामनः, आनन्दवर्धनः, कुन्तकः, भामः। समीचीनम् उत्तरं ये जानन्ति अपि वक्तुम् अर्हन्ति एव। अत्र समीचीनम् उत्तरं किं भवति? अलङ्कारशास्त्रस्य प्रवर्तकः आचार्यः भवति भामः इति। अत्र समीचीनं विकल्पः भवति भामः। परवर्ती प्रश्नं प्रति गच्छामः। नाटकेषु सन्धीनां संख्या का? नाटकेषु सन्धीनां संख्या का अस्ति? 7, 6, 5, 4। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। नाटकेषु सन्धीनां संख्या का अस्ति? पश्यामः चेत् अत्र सन्धीनां संख्या भवति एव 5। तृतीय विकल्प एव अत्र समीचीनं भवति। नाटकेषु सन्धीनां संख्या अस्ति 5 इति। परवर्ती वाक्यमस्ति वाक्यं रसात्मकं काव्यम् इति कस्य कथनं? वाक्यं रसात्मकं काव्यम् इति कस्य कथनं भवति? मम्मटस्य, महिमाभट्टस्य, विश्वनाथस्य, विद्यानाथस्य। पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति एव वाक्यं रसात्मकं काव्यम्। एतद् वाक्यं भवति विश्वनाथस्य। साहित्यदर्पणतः एव गृहीतः अस्ति। साहित्यदर्पणस्य रचनाकारः भवति विश्वनाथकविराजः इति। सम्यक् विकल्पः अत्र भवति एव विश्वनाथस्य। वाक्यं रसात्मकं काव्यम् इति कस्य कथनं? विश्वनाथस्य कथनं भवति। कुतः गृहीतः अस्ति इत्युक्ते साहित्यदर्पणात् एव गृहीतः अस्ति। परवर्ती प्रश्नं प्रति गच्छामः। एकस्मात् एव शब्दात् मुख्यतया अर्थद्वयोः उपस्थितिः कस्मिन् अलङ्कारे भवति? एकस्मात् एव शब्दात् मुख्यतया अर्थद्वयोः उपस्थितिः कस्मिन् अलङ्कारे भवति? 4 विकल्पाः सन्ति। अलङ्कारसन्दर्भात् प्रश्नः अस्ति। उपमायान्, अनुप्रासे, श्लेषे, यमके। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। अत्र समीचीनम् उत्तरं किं भवति? एकस्मात् एव शब्दात् मुख्यतया अर्थद्वय उपस्थितिः कस्मिन् अलङ्कारे भवति? यमक अलङ्कारे भवति। कुत्र इत्युक्ते यमक अलङ्कारे। यमक अलङ्कारे एकः शब्दः भवति, तत्रापि भिन्नभिन्न अर्थः अपि आगच्छति एव। परवर्ती प्रश्नः अस्ति अविरोध अपि विरोधवत् भानं कुत्र? प्रश्न एकवारं पुनश्च अवगच्छन्तु। अविरोधे अपि विरोधोवत् भानं कुत्र? विरोधे, पर्यायोक्ते, पर्याये, दीपके। समीचीनम् उत्तरम् अत्र किं भवति अपि भवन्तः वक्तुम् अर्हन्ति। अविरोधे अपि विरोधवत् भानं कुत्र भवति? पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति एव प्रथम विकल्प विरोधे एव भवति। परवर्ती प्रश्नं प्रति गच्छामः। काव्यशास्त्रे 4 विकल्पाः सन्ति। 3, 5, 1, 64। अत्र पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति एव तृतीय विकल्पः एकमेव। काव्यशास्त्रे उभय अलङ्कार संख्या कियती भवति? 1 एव भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। 17 प्रश्नः अस्ति। व्यवहार
समारोपात् विशेषतः कः अलङ्कारः ज्ञायते। सम्प्रति महाभारत सम्बन्धीय प्रश्नाः समाप्ताः जाता। इदानीं प्रश्नाः ये सन्ति अलङ्कारसन्दर्भात् एव अधिकाधिकप्रश्नाः सन्ति एव। व्यवहारसमारोपात् विशेषतः कः अलङ्कारः ज्ञायते। काव्यलिङ्गम् अनुप्रासः क्षम्यतां काव्यलिङ्गम् अप्रस्तुतप्रशंसा निदर्शन समासोक्ति एवं प्रकारेण चत्वारि विकल्पाः सन्ति एव। समीचीनम् उत्तरं किं भवति भवन्तः वक्तुम् अर्हन्ति एव। अत्र एतेषु चतुर्षु विकल्पेषु समीचीनम् उत्तरं किं भवति। काव्यलिङ्गम् अथवा अप्रस्तुता प्रशंसा निदर्शना समासोक्ति किं सम्यक् उत्तरं भवति भवन्तः वक्तुम् अर्हन्ति एव। पश्यामः चेत् व्यवहार समारोपात् विशेषतः समासोक्ति अलङ्कारः एव ज्ञायते। परवर्ती प्रश्नः अस्ति काव्यमीमांसा इति कस्य कृति अस्ति। काव्यमीमांसा इति कस्य कृति भवति। राजशेखरस्य, भोजराजस्य, विद्याधरस्य, जयदेवस्य। समीचीनम् उत्तरं किं भवति अपि भवन्तः वक्तुम् अर्हन्ति एव। काव्यमीमांसा इति कस्य कृति भवति। राजशेखरस्य, भोजराजस्य, विद्याधरस्य, जयदेवस्य। जयदेवस्य कृति तु जानन्ति एव प्रायतः भवन्तः। जयदेवस्य एका एव कृतिः अस्ति, तद् भवति गीतगोविन्दम् इति। अत्र समीचीनम् उत्तरं किं भवति। काव्यमीमांसा भवति राजशेखरस्य कृति। काव्यमीमांसा कस्य कृति भवति। राजशेखरस्य कृति वर्तते एव काव्यमीमांसा। परवर्ती प्रश्नः अस्ति कः ययावर्यः इति ख्यातः। ययावर्यः इति जाजावरः। ययावर्यः इति ख्यातः मुक्कुलभट्टः, राजशेखरः, आनन्दवर्धनः, हेमचन्द्रः। समीचीनम् उत्तरं किम् अस्ति भवन्तः वक्तुम् अर्हन्ति एव। कः ययावर्यः इति ख्यातः। मुक्कुलभट्टः, राजशेखरः, पुनश्च आनन्दवर्धनः, हेमचन्द्रः। पश्यामः चेत् अत्र समीचीनम् उत्तरं भवत्येव। यायावर्यरूपेण प्रसिद्धः भवति राजशेखरः इति। क्षम्यतां जाजावररूपेण प्रसिद्धः ख्यातः भवति राजशेखरः इति। परवर्ती प्रश्नं प्रति गच्छामः। 20तमः प्रश्नः अस्ति कः रसत्वम् इति। परवर्ती प्रश्नः अस्ति कः रसत्वम् इति। सात्विकः, विभावः, स्थायीभावः, अनुभावः। चत्वारि विकल्पाः सन्ति। कः रसत्वम् इति ये जानन्ति वदन्तु एव। सात्विकः, विभावः, स्थायीभावः, अनुभावः। चत्वारि विकल्पाः सन्ति एव। पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति एव। चतुर्थविकल्पः अनुभावः इति। कः रसत्वम् इति इत्युक्ते अनुभावः एव तत्र भवति रसत्वम् इति। परवर्ती प्रश्नः अस्ति बालभारतम् इति कस्य कृतिः अस्ति। 21 प्रश्नः अस्ति बालभारतं नाम्ना बालभारतं कस्य कृतिः भवति। कुमारिलभट्टस्य, राजशेखरस्य, पाणिनेः, व्यासदेवस्य। बालभारतम् इति अथवा एतत् कस्य कृतिः वर्तते। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। बालभारतस्य इति रचनाकारः कः अस्ति। पश्यामः चेत् अत्र सम्यक् उत्तरं भवति एव। राजशेखरं बालभारतं भवति राजशेखरस्य कृतिः। बालभारतस्य रचनाकारः कः अस्ति। राजशेखरः एव भवति बालभारतस्य रचनाकारः। तथैव पाणिनेः रचना किम् अस्ति एतदपि ज्ञातव्यं। पाणिनेः रचना द्वयम् अस्ति। नाम प्रारम्भिकसमये संस्कृतव्याकरणक्षेत्रे तस्य प्रमुखम् अवदानं भवति, यस्य नाम भवति पाणिनीयव्याकरणम्। अन्यमेकमपि नाटकम् अस्ति जम्भूरिलविवाहम् इति। व्यासदेवस्य तु विषये न वक्तव्यमेव। व्यासदेवस्य 18 पुराणानि सन्ति। महाभारतस्य रचयिता अस्ति, पुनश्च वेदान्तदर्शनस्य प्रणेता अस्ति। परित्यजन्तु एव, अग्रे गच्छामः। विभावानुभाव अभिव्यक्तिचारी संयोगगात्र सन्निष्पत्तिः इति कस्य वचनं। भरतमुनेः, गौढान्यस्य, पुनश्च गोपदेवस्य, विष्णुशर्मणः। समीचीनम् उत्तरं किम् अस्ति भवन्तः वक्तुम् अर्हन्ति एव। अत्र पश्यामः चेत् विभाव अनुभाव व्यक्तिविचारः, विभाव अनुभाव व्यभिचार अरिसंयोगात् सन्निष्पत्तिः इति कस्य वचनं भवति। पुनश्च एकवारं वदामि, स्पष्टरूपेण पश्यन्तु। विभार अनुभार व्यभिचार, विभाव अनुभाव व्यभिचारी संयोगात् सन्निष्पत्तिः इति कस्य वचनं भवति। समीचीनम् उत्तरम् अत्र किं भवति वक्तुम् अर्हन्ति एव। अत्र पश्यामः चेत् समीचीनम् उत्तरं भवति भरतमुनेः। एतद् उक्ति भवति अथवा एतद् वचनं भवति भरतमुनेः एव भवति। परवर्ती प्रश्नं प्रति गच्छामः। मेघदूतं पुनश्च कालिदाससन्दर्भात् एव आगच्छति एव प्रश्नः। मेघदूतं किम् अस्ति। महाकाव्यं भवति,
नाटकं भवति, एकं खण्डकाव्यम् अस्ति, रूपकम् अस्ति। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। मेघदूतम् एकं किम् अस्ति पश्यामः चेत् कालिदासस्य सप्तकृतयः सन्ति, पूर्वमपि स्पष्टतां कृतवान्। नाम महाकाव्यद्वयं, नाटकत्रयं, खण्डकाव्यद्वयं। महाकाव्यद्वयम् आगच्छति कुमारसम्भवं पुनश्च रघुवंश इति। नाटकत्रयं भवति, त्रीणि नाटकानि सन्ति। प्रारम्भिकसमये प्रथमनाटके आगच्छति अभिज्ञानशाकुन्तलं, मालविक अग्निमित्रं, पुनश्च विक्रमोर्वशीयम्। इतोपि खण्डकाव्यद्वयम् अस्ति, एकमस्ति ऋतुसंहारः, पुनश्च अपरम् एकं भवति मेघदूतम्। अतः अनेन भवन्तः ज्ञातुं पारयन्ति एतत् किमस्ति मेघदूतमेकं भवति खण्डकाव्यम् इति। एतदपि किञ्चित् अवगच्छन्तु, नाटकं पुनश्च रूपकं मध्ये तथा प्रभेदः नास्ति एव। नाटकं रूपकम् अर्थं प्रायः समानः एव भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। कादम्बरी कथा काव्यं केन समाप्तिगतम्? कादम्बरी भवन्तः जानन्ति, बाणभट्टस्य नाम प्रसिद्धा कृति भवति एव। अतः प्रश्नमत्र करोति, कादम्बरी काव्यं केन समाप्तिगतं? भूषणभट्टेन, वामनभट्टेन, अर्णभट्टेन, मम्मटभट्टेन। पश्यामः चेत् यदा बाणभट्टस्य रचनाकारः क्षम्यतां कादम्बरी इत्यस्य रचनाकारः बाणभट्टः आरम्भं करोति, तस्य मृत्युसमये स तस्य पुत्रद्वयम् आहूयति। पुत्रद्वयं समाहूय प्रश्नं करोति, एतस्य एकं वृक्षं प्रदर्श्य प्रश्नं करोति, वृक्षं दृष्ट्वा किमपि वदन्तु इति। अनन्तरं तस्य लघुपुत्र इत्युक्ते कनिष्ठपुत्र यद् वदति तदनुगुणमेव तस्मै एव स दायित्वं ददाति कादम्बरी इति ग्रन्थस्य समाप्तिनिमित्तं। तस्य नाम भवति अन्नभट्ट इति। सम्यक् विकल्पत्र भवति अर्णभट्टेन। कादम्बरी कथाकाव्यं केन समाप्तिगतं, केन समाप्तिकृतम् इत्युक्ते अर्णभट्टेन एव समाप्तिकृतमेव। परवर्ती प्रश्नः अस्ति, कालिदासस्य प्रसिद्धग्रन्थानां संख्या। पूर्वम् एतस्य प्रश्नस्य उत्तरं वारत्रयम् उक्तवान् एव। कालिदासस्य प्रसिद्धग्रन्थानां संख्या भवति 7। नाटकत्रयं, क्षम्यतां, नाम महाकाव्यद्वयं, पुनश्च खण्डकाव्यद्वयं। नाटकत्रिषु नाटकेषु अभिज्ञानशाकुन्तलं, विक्रमोर्वशीयं, मालविक अग्निमित्रं। प्रथमं नाटकं भवति मालविक अग्निमित्रं। कुमारसम्भवं, पुनश्च द्वितीय अस्ति कुमारसम्भवात् परं रघुवंशं। कुमारसम्भवं गद्यं नाम महाकाव्यं भवति। प्रथमं नाटकं भवति मालविक अग्निमित्रं, प्रथमं गद्यकाव्यं, प्रथमं नाटकं भवति मालविक अग्निमित्रं, प्रथमं महाकाव्यं भवति कुमारसम्भवं। इतोपि खण्डकाव्यद्वयम्, एकम् अस्ति ऋतुसंहारः, पुनश्च मेघदूतं। प्रथमकृति भवति एव तस्य ऋतुसंहारः इति। परवर्ती प्रश्नं प्रति गच्छामः। मालविक अग्निमित्रस्य नायिका का? मालविक अग्निमित्रं यत् भवति कालिदासस्य एका कृतिः अस्ति, तत्र नायिका का भवति? पश्यामः चेत् तत्र नायिका भवति मालविका इति, तस्य नाम्ना एव भवति। कालिदासस्य प्रथमं नाटकं भवति मालविक अग्निमित्रं, तत्र नायिका भवति मालविका। उर्वशी कुत्र भवति? विक्रम उर्वशीय नाटके एव उर्वशी नायिका भवति। तथा वासवदत्ता कुत्र अस्ति? वासवदत्ता भवति नायिका भवति स्वप्नवासवदत्ते एव। स्वप्नवासवदत्तं नाटकं भवति एव भासस्य कृति। पुनश्च मेत्नका भवति अभिज्ञानशाकुन्तले शकुन्तलयाः माता भवति। अस्तु, अग्रे गच्छामः परवर्ती प्रश्नं प्रति। अत्र उत्तरं ज्ञातवन्तः। मालविक अग्निमित्रम्, अत्र नायिका का अस्ति? मालविका एव अत्र नायिका भवति। परवर्ती प्रश्नः अस्ति, तत्र श्लोको चतुष्टयम् इति शब्दः किं नाटकम् अधिकुरुते? इत्युक्ते तत्र श्लोकचतुष्टयम् एतद् वाक्यं कस्य नाटकस्य कृते एव अस्ति? वेणीसंहारं, मुद्राराख्यासं, मृच्छकटिकम्, अभिज्ञानशाकुन्तलं। 4 प्रसिद्धानि नाटकानि सन्ति एव। मुद्राराख्यासम् अस्ति, पुनश्च मृच्छकटिकम् अस्ति, अभिज्ञानशाकुन्तलम् अस्ति, वेणीसंहारः अस्ति। पश्यामः चेत् तत्र समीचीनम् उत्तरं भवति। तत्र श्लोको चतुष्टयम् इत्युक्ते अभिज्ञानशाकुन्तलस्य एव एतद् वाक्यं भवति एव। अभिज्ञानशाकुन्तले एव एतद् वाक्यं वदति। वेणीसंहार, मुद्राराख्यास, मृच्छकटिक, एतेषां विषये जानीमः। मृच्छकटिकस्य रचनाकारः भवति शूद्रकः। तथैव वेणीसंहारस्य रचनाकारः भवति एव भट्टनारायणः। मुद्राराख्यासस्य रचनाकारः भवति विशाखदत्तः। मृच्छकटिकस्य शूद्रकः। एतेषां विषये अपि ज्ञातव्यमेव। अभिज्ञानशाकुन्तलं कालिदासः, वेणीसंहारः भट्टनारायणः, मुद्राराख्यासं विशाखदत्तः, मृच्छकटिकं शूद्रकः। परवर्ती प्रश्नं प्रति गच्छामः। अर्थगौरवम् इति वैशिष्ट्यं कस्य प्रसिद्धम् अस्ति? प्रसिद्धम् एकं श्लोकम् अस्ति। एतत् श्लोकं प्रारम्भिकसमये श्रावयामि। उपमा कालिदासस्य भारवे अर्थगौरवं दण्डीनः पदलालित्यं माघे सन्ति त्रयोः गुणाः।
अनेन श्लोकेन भवन्तः ज्ञातवन्तः एव अर्थगौरवमिति कस्य वैशिष्ट्यं भवति। माघस्य, भारवेः, कालिदासस्य, दण्डिनः। पश्यन्तु एकवारं पुनश्च दर्शयामि। किमस्ति उपमा कालिदासस्य, अतः कालिदासस्य भवितुं न अर्हति, यतोहि उपमा गुणाः सन्ति, उपमा अलङ्कारस्य सह प्राधान्यं तत्र अस्ति, अतः कालिदासः भवितुं न अर्हति। उपमा कालिदासस्य भारवे अर्थगौरवम्, भारवेः सन्निकटे अर्थस्य महत्त्वं भवति। उपमा कालिदासस्य भारवे अर्थगौरवम्। दण्डीनः पदलालित्यं, पदस्य महत्त्वं दण्डीनां समीपे अस्ति, अतः एतदपि भवितुं न अर्हति। माघे सन्ति त्रयः गुणाः, अतः एतदपि भवितुं न अर्हति, यतोहि माघस्य समीपे उपमा अस्ति, पुनश्च पदलालित्यमपि अस्ति, अतः सम्यक् विकल्पः अत्र भवति भारवे इति। परवर्ती प्रश्नं प्रति गच्छामः। मालतीमाधवं कः रचितवान्? मालतीमाधवं कस्य रचना अस्ति? भारवीः, माघः, भवभूतिः, कालिदासः। चत्वारः विकल्पाः सन्ति एव। सम्यक् उत्तरं किं भवति भवन्तः वक्तुम् अर्हन्ति एव। अत्र समीचीनम् उत्तरं किं भवति पश्यामः चेत् अत्र समीचीनं विकल्पः भवति एव, भवभूते एव रचना भवति एव मालतीमाधवम् इति। भवभूते कृतित्रयमेव भवति, एकम् अस्ति मालतीमाधवं, पुनश्च अस्ति महावीरचरितं, पुनश्च अस्ति उत्तररामचरितम्। एतत् त्रयं भवति एव भवभूते कृतित्रयं। प्रारम्भिकसमये मालतीमाधवं, पुनश्च महावीरचरितं, पुनश्च अस्ति उत्तररामचरितम्। एवं प्रकारेण कृतित्रयमेव तस्य प्रसिद्धं भवति एव। अन्तिमं प्रश्नं प्रति गच्छामः। एतेषु कस्य कर्ता जयदेवः? अत्यन्त सरल प्रश्नः अस्ति। एतेषु कस्य कर्ता जयदेवः भवति? मेघदूतस्य, दशग्रीववधस्य, प्रतिमानाटकस्य, गीतगोविन्दस्य। पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति। गीतगोविन्दस्य रचनाकारः भवति जयदेवः। मेघदूतस्य रचनाकारः भवति कालिदासः। प्रतिमानाटकस्य रचनाकारः भवति महाकवि भासः एव। अत्र समीचीनम् उत्तरं तत्र किं भवति? गीतगोविन्दस्य इति। मित्राणि, एतदेव अद्यतनसत्रमासीत्, यत्र वयं खलु चर्चितवन्तः संस्कृतसाहित्यसम्बन्धीय केचन मुख्यप्रश्नोत्तराणां विषये, ये खलु अत्यन्तपरीक्षोपयोगिनः अपि सन्ति। पुनश्च मिलामः आगामिसत्रे, तावत्पर्यन्तं विरमामि। जयतु भारतं, वन्दे संस्कृतं, वन्दे मातरं। धन्यवादः मित्राणि, नमस्कारः।